శ్రీ మహాలక్ష్మీ నమః. లక్ష్మీ సూక్తం. పద్మాననే పద్మవిపద్మపత్రే పద్మప్రియే పద్మదళాయతాక్షి విశ్వప్రియే విష్ణుమనోనుకూలే త్వత్పాదపద్మం మయి సన్నిధత్స్వ. పద్మాననే పద్మ ఊరు పద్మాక్షి పద్మశంభవే తన్మే భజసి పద్మాక్షి येन सौख्यं लभाम्यहम्. अस्वदाये गोदाये धनदाये महाधने धनं मे जुषतां देवे सर्वकामांश्च देहि मे. पुत्रपौत्रधनं धान्यं हस्त्यश्वाश्वतरे रथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे. धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनवश्विना. वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः. न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्त्या श्रीसूक्तजापिनां. सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं. विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमाम्यच्युतवल्लभां. महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्. आनन्दः कर्दमः श्रीदश्चिक्लीत इति विश्रुताः ऋषयः श्रियः पुत्राश्च श्रीर्देवीर्देवतामताः. ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा. श्रीर्वर्चस्व मायुष्य मारोग्य माविधाक्षो भवानं महीयते. धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः शतसंवत्सरं दीर्घमायुः. ऋग्वेदोक्तं श्रीसूक्तं श्रीलक्ष्मी सूक्तं सम्पूर्णम्.